अथ 70तमः सर्गः। तौ तु तत्र स्थितौ दृष्ट्वा भ्रातरौ रामलक्ष्मणौ बाहुपाशपरिक्षिप्तौ कबन्धो वाक्यमब्रवीत्। तिष्ठतः किम् नु माम् दृष्ट्वा क्षुधार्तम् क्षत्रियर्षभौ। आहारार्थम् तु सन्दिष्टौ दैवेन हतचेतनौ। तच्छ्रुत्वा लक्ष्मणो वाक्यम् प्राप्तकालम् हितम् तदा। उवाचार्तिसमापन्नो विक्रमे कृतनिश्चयः। त्वाम् च माम् च पुरातूर्णमादत्ते राक्षसाधमः। तस्मादसिभ्यामस्याशु बाहू छिन्दावहे गुरु। भीषणोऽयम् महाकायो राक्षसो भुजविक्रमः। लोकम् ह्यतिजितम् कृत्वा ह्यावाम् हन्तुमिहेच्छति। निश्चेष्टानाम् वधो राजन् कुत्सितो जगतीपतेः। क्रतुमध्योपनीतानाम् पशूनामिव राघव। एतत्सञ्जल्पितम् श्रुत्वा तयोः क्रुद्धस्तु राक्षसः। विदार्यास्यम् ततो रौद्रम् तौ भक्षयितुमारभत। ततस्तौ देशकालज्ञौ खड्गाभ्यामेव राघवौ। अच्छिन्दन्ताम् सुसंहृष्टौ बाहू तस्याम् सदेशतः। दक्षिणो दक्षिणम् बाहुमसक्तमसिना ततः। चिच्छेदरामो वेगेन सव्यम् वीरस्तु लक्ष्मणः। सपपातमहाबाहुश्छिन्न बाहुर्महास्वनः। खञ्चगाञ्च दिशश्चैव नादयञ्जलदो यथा। सनिकृत्तौ भुजौ दृष्ट्वा शोणितौघपरिप्लुतः। दीनः पप्रच्छतौ वीरौ कौयुवामिति दानवः। इति तस्य ब्रुवाणस्य लक्ष्मणः शुभलक्षणः। शशंस तस्य काकुत्स्थम् कबन्धस्य महाबलः। अयमिक्ष्वाकुदायादो रामो नाम जनैः श्रुतः। तस्यैवावरजम् विद्धि भ्रातरम् माम् च लक्ष्मणम्। मात्रा प्रतिहते राज्ये रामः प्रव्राजितो वनम्। मया सह चरत्येष भार्यया च महद्वनम्। अस्य देवप्रभावस्य वसतो विजने वने। रक्षसापहृता भार्यायामिच्छन्ता विहागतौ। त्वम् तु को वा किमर्थम् वा कबन्धसदृशो वने। आस्येनोरसि दीप्तेन भग्नजङ्घो विचेष्टसे। एवमुक्तः कबन्धस्तु लक्ष्मणेनोत्तरम् वचः। उवाच वचनम् प्रीतस्तदिन्द्रवचनम् स्मरन्। स्वागतम् वाम् नरव्याघ्रौ दिष्ट्या पश्यामि वामहम्। दिष्ट्या चेमौ निकृतौ मे युवाभ्याम् बाहुबन्धनौ। विरूपम् यच्च मे रूपम् प्राप्तम् ह्यविनयाद्यथा। तन्मे शृणु नरव्याघ्र तत्त्वतः शंसतस्तव। इत्यार्षे श्रीमद् रामायणे वाल्मीकीये आदिकाव्ये अरण्यकाण्डे 70तमः सर्गः।